श्री गौ प्रशंसा स्तोत्रम् दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा
जिह्वायां तु सरस्वती, खुरमध्ये तु गंधर्वाः, खुराग्रेषु च पन्नगाः, सर्वसंधिषु साध्याश्च, चंद्रादित्यौ तु लोचने, ककुदे सर्वनक्षत्रा, लांगूले धर्म आश्रितः, अपाने सर्वतीर्थानि, प्रसवे जाह्नवी नदी, नानाद्वीप समाकीर्णा, चत्वारः सागरास्तथा, ऋषयो रोमकूपेषु, गोमये पद्मधारिणी, रोमेषु सन्ति विद्याश्च, त्वक्केशेषु अयनद्वयम्, धैर्यं धृतिश्च शान्तिश्च, पुष्टिः वृद्धिस्तथैव च, स्मृतिर्मेधा तथा लज्जा, वपुः कीर्तिः तथैव च, विद्या शान्तिर्मतिः चैव, सन्नतिः परमा तथा, गच्छन्तम् अनुगच्छन्ति, एता गावो न संशयः, दन्तेषु मरुतो देवा, जिह्वायां तु सरस्वती, खुरमध्ये तु गन्धर्वाः, खुराग्रेषु च पन्नगाः, सर्वसन्धिषु साध्याश्च, चन्द्रादित्यौ तु लोचने, ककुदे सर्वनक्षत्रा, लांगूले धर्म आश्रितः, अपाने सर्वतीर्थानि, प्रसवे जाह्नवी नदी, नानाद्वीप समाकीर्णा, चत्वारः सागरास्तथा, ऋषयो रोमकूपेषु, गोमये पद्मधारिणी, रोमेषु सन्ति विद्याश्च, त्वक्केशेषु अयनद्वयम्, धैर्यं धृतिश्च शान्तिश्च, पुष्टिः वृद्धिस्तथैव च, स्मृतिर्मेधा तथा लज्जा, वपुः कीर्तिः तथैव च, विद्या शान्तिर्मतिः चैव, सन्नतिः परमा तथा, गच्छन्तम् अनुगच्छन्ति, एता गावो न संशयः, दन्तेषु मरुतो देवा, जिह्वायां तु सरस्वती, खुरमध्ये तु गन्धर्वाः, खुराग्रेषु च पन्नगाः, सर्वसन्धिषु साध्याश्च, चन्द्रादित्यौ तु लोचने, ककुदे सर्वनक्षत्रा, लांगूले धर्म आश्रितः, अपाने सर्वतीर्थानि, प्रसवे जाह्नवी नदी, नानाद्वीप समाकीर्णा, चत्वारः सागरास्तथा, ऋषयो रोमकूपेषु, गोमये पद्मधारिणी, रोमेषु सन्ति विद्याश्च, त्वक्केशेषु अयनद्वयम्, धैर्यं धृतिश्च शान्तिश्च, पुष्टिः वृद्धिस्तथैव च, स्मृतिर्मेधा तथा लज्जा, वपुः कीर्तिः तथैव च, विद्या शान्तिर्मतिः चैव, सन्नतिः परमा तथा, गच्छन्तम् अनुगच्छन्ति, एता गावो न संशयः, दन्तेषु मरुतो देवा, जिह्वायां तु सरस्वती, खुरमध्ये तु गन्धर्वाः, खुराग्रेषु च पन्नगाः, सर्वसन्धिषु साध्याश्च, चन्द्रादित्यौ तु लोचने, ककुदे सर्वनक्षत्रा, लांगूले धर्म आश्रितः, अपाने सर्वतीर्थानि, प्रसवे जाह्नवी नदी, नानाद्वीप समाकीर्णा, चत्वारः सागरास्तथा, ऋषयो रोमकूपेषु, गोमये पद्मधारिणी, रोमेषु सन्ति विद्याश्च, त्वक्केशेषु अयनद्वयम्, धैर्यं धृतिश्च शान्तिश्च, पुष्टिः वृद्धिस्तथैव च, स्मृतिर्मेधा तथा लज्जा, वपुः कीर्तिः तथैव च, विद्या शान्तिर्मतिः चैव, सन्नतिः परमा तथा, गच्छन्तम् अनुगच्छन्ति, एता गावो न संशयः, दन्तेषु मरुतो देवा, जिह्वायां तु सरस्वती, खुरमध्ये तु गन्धर्वाः, खुराग्रेषु च पन्नगाः,
सर्वसंधिषु साध्याश्च चंद्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तुलोचने ककुदे सर्वनक्षत्रा
लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी
नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लाङ्गूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा
ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च
त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च
पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा
वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिरमतिः चैव सन्नतिः परमा तथा
गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः दन्तेषु मरुतो देवा जिह्वायां तु सरस्वती खुरमध्ये तु गन्धर्वाः खुराग्रेषु च पन्नगाः सर्वसन्धिषु साध्याश्च चन्द्रादित्यौ तु लोचने ककुदे सर्वनक्षत्रा लांगूले धर्म आश्रितः अपाने सर्वतीर्थानि प्रसवे जाह्नवी नदी नानाद्वीप समाकीर्णा चत्वारः सागरास्तथा ऋषयो रोमकूपेषु गोमये पद्मधारिणी रोमेषु सन्ति विद्याश्च त्वक्केशेषु अयनद्वयम् धैर्यं धृतिश्च शान्तिश्च पुष्टिः वृद्धिस्तथैव च स्मृतिर्मेधा तथा लज्जा वपुः कीर्तिः तथैव च विद्या शान्तिर्मतिः चैव सन्नतिः परमा तथा गच्छन्तम् अनुगच्छन्ति एता गावो न संशयः
दन्तेषु मरुतो देवा, जिह्वायां तु सरस्वती, खुरमध्ये तु गन्धर्वाः, खुराग्रेषु च पन्नगाः, सर्वसन्धिषु साध्याश्च, चन्द्रादित्यौ तु लोचने, ककुदे सर्वनक्षत्रा, लांगूले धर्म आश्रितः, अपाने सर्वतीर्थानि, प्रसवे जाह्नवी नदी, नानाद्वीप समाकीर्णा, चत्वारः सागरास्तथा, ऋषयो रोमकूपेषु, गोमये पद्मधारिणी, रोमेषु सन्ति विद्याश्च, त्वक्केशेषु अयनद्वयम्, धैर्यं धृतिश्च शान्तिश्च, पुष्टिः वृद्धिस्तथैव च, स्मृतिर्मेधा तथा लज्जा, वपुः कीर्तिः तथैव च, विद्या शान्तिर्मतिः चैव, सन्नतिः परमा तथा, गच्छन्तम् अनुगच्छन्ति, एता गावो न संशयः, इति श्रीगौमाता स्तोत्रम् सम्पूर्णम्।